ॐ येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि नित्यजम्। योगेन चित्तस्य पतेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातूनामुपारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टुपसङ्ख्यानवति शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। इदानीं तुल्यास्य प्रयत्नं सवर्णम् इति नवमं सूत्रम् आरभ्यते। सूत्रकारः संज्ञा प्रकरणेऽस्मिन् तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रं विरचयति। अस्य रचनस्य किं तात्पर्यम्? अस्य सूत्रस्य निर्मितिः किमर्थम् इति चेत् तत्र अयुण् इति आरभ्य वर्णसमाम्नाये पठितानां वर्णानां संज्ञाम् आरभ्य इदानीं तेषु अपठितानां वर्णानामपि अजादिसंज्ञालाभाय किं करोति एषः सूत्रकारः इति चेत् तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रं करोति। पश्यामः। दृश्यते वा? आम् महोदय। तुल्यास्य प्रयत्नं सवर्णम् आभ्यन्तरप्रयत्नसमानानां स्थानतुल्यानां च वर्णानां सवर्णसंज्ञाविधायकं सूत्रमिदम्। येषां तत्र प्रयत्नः द्विविधः स्मृतः स्यात् सर्वैः। आभ्यन्तरप्रयत्नः बाह्यप्रयत्नः इति। तत्र आभ्यन्तरप्रयत्नसमानानां येषां वर्णानाम् आभ्यन्तरप्रयत्नः समानः भवति तेषां तेनैव सह स्थानसमानानां येषां स्थानमपि समानम् आभ्यन्तरप्रयत्नोऽपि समानः तदा तेषां परस्परं किं भवति सवर्णसंज्ञा भवति इति सवर्णसंज्ञाविधायकं सूत्रमिदं। तत्र माहेश्वरसूत्रेषु किमस्ति? अ इ उण् लृक् ए ओङ् ऐ औच् इति एवं क्रमः तत्र वर्तते। तत्र अजादिषु दीर्घाः प्लुताः नोपदिष्टाः अस्ति वा? एवम् अ इ उण् इत्यत्र दीर्घवर्णानाम् उपदेशः नास्ति, प्लुतवर्णानाम् उपदेशोऽपि नास्ति, सानुनासिकानां तेषाम् उपदेशः नास्ति, उदात्त अनुदात्त स्वरितानाम् उपदेशः नास्ति। तथापि तेषां सर्वेषां प्रभेदानाम् अ इति अकारेण ग्रहणं यथा स्यात् तत् कथा भवति? अकारेण सर्वेषाम् अकारप्रभेदानां ग्रहणं कदा भवति? यदा अणुदित् सवर्णस्य च प्रत्ययः इति सूत्रेण तस्य ग्रहणं भवति। एवं वा? अण्वर्णाः उदित्वर्णाः सवर्णानां ग्राहकाः भवन्ति इति सवर्णस्य संज्ञा स्यात् इति सूत्रमिदस्ति। तत्र किम् अपेक्षितम् इति चेत् तत्र सवर्णसंज्ञा अपेक्षिता भवति। येषां सवर्णम् इति संज्ञा अस्ति ते परस्परं ते अकारग्रहणेन गृह्यन्ते। तेषां ग्रहणम् अकारग्रहणेन इकारग्रहणेन तत्तद्वर्णग्रहणेन गृह्यते इति तत्र सूत्रस्य अर्थः वर्तते। तद्लाभाय तत्र अकारग्रहणेन अकारप्रभेदानां ग्रहणं यथा स्यात् इत्येवमर्थं या सवर्णसंज्ञा अपेक्षिता वर्तते तां सवर्णसंज्ञाम् अत्र सूत्रे विदधाति सूत्रकारः। तुल्यास्य प्रयत्नं सवर्णम्। माहेश्वरसूत्रेषु अपठितानां वर्णानाम् अजादिसंज्ञालाभो अस्य सूत्रस्य अन्यतमं प्रयोजनम्। इदमेव प्रयोजनम् इति न, इदमपि एकं प्रयोजनं। साक्षात् प्रयोजनं तु अग्रे वर्तते, इदमपि एकं प्रयोजनम्। अवगतं वा?
इदानीं तत्र किं किम् अस्ति पदे? तुल्य आस्य प्रयत्नम् इति एकं पदं, सवर्णम् इति द्वितीयं पदं। तुल्यास्य प्रयत्नम् इति एकं पदं, सवर्णम् इति अपरं पदं। तत्र तुल्यशब्दस्य को अर्थः? तुलया सम्मितं तुल्यं। तुला इति किं? तुला इति कन्नडभाषायां तक्कडी इति वदन्ति, हिन्दीभाषायां Balance. तराजु, बैलेन्स्, तराजु इति वदन्ति हिन्दीभाषायाम्। अन्यासु भाषासु अहं न जानामि। बैलेन्स्। एवं च एतत् तुला भवति तुलया सम्मितं यद्वस्तु तुलया सम्मितं, सम्यक् परिमितं यद्वस्तु तत् तुल्यम् इति उच्यते। तुलया सम्मितं तुल्यं, यद्वस्तु तुलया सम्मीयते, सम्यक् मीयते, मानं क्रियते यस्य, तस्य वस्तुनः तुल्यम् इति व्यवहारः। तुल्यम् इत्युक्ते तुलया सम्मितम् इति। कथं सिद्ध्यति? नव्वयो धर्म विषमूल मूल सीतातुलाभ्यस्तार्य तुल्य प्राप्तवध्यानाम्य समसमित सम्मितेषु इति एकं सूत्रं वर्तते। कुत्र? चतुर्थाध्यायस्य चतुर्थे पादे वर्तते तत् सूत्रम्। यदि शक्यते चेत् एकनवतितमं वा? साधु। 4491 नव्वयो धर्म विषमूल मूल सीतातुलाभ्यस्तार्यतुल्य प्राप्तवध्यनाम्य समय समेत सम्मितेषु इति तत्र सूत्रम्। तत्र नव्वयो धर्म विषमूल मूल सीतातुलाभ्यः एतेभ्यः शब्देभ्यः येषु अर्थेषु यत् इति प्रत्ययो भवति। प्राघ्यताद्यत् इति सूत्रं वर्तते, तत्रैव प्रकरणं। प्राघ्यताद्यत् इति सूत्रं लब्धं वा? प्राघ्यताद्यत् सूत्रं लब्धं वा? ततः हितशब्दः कुत्र वर्तते? पंचमाध्यायस्य प्रथमे पादे तस्मै हितम् इति पंचमं सूत्रं 515। तस्मै हितम् इति सूत्रं। तस्य अधिकारः यावत्पर्यन्तम् अथवा तस्मै हितम् इति सूत्रपर्यन्तं यत् प्रत्ययः अधिक्रियते। प्राग् हितात् यत् इति सूत्रं। यदि विशेषप्रत्ययाः विधीयन्ते तर्हि ते भवन्ति, नो चेत् सामान्यतः यत् इति प्रत्ययः भवति। प्राग् हितात् यत् प्रत्ययो भवति। एवं नव्वयो धर्म विषमूल मूल सीतातुलाभ्यः एतेभ्यः शब्देभ्यः तार्य तुल्य प्राप्य वध्य नाम्य समा समित सम्मित येषु अर्थेषु यत् प्रत्ययो भवति। तुला शब्दात् सम्मित इत्यस्मिन् अर्थे यत् प्रत्ययः भवति। कस्मिन् किं वा स्यात्? तत्र तृतीया इति अनुवर्तते, तेन इति किमपि अनुवर्तते नाम पश्यामः। तृतीया समर्थात् इति अनुवर्तते। तृतीया समर्थात् तुला शब्दात् यत् प्रत्ययो भवति सम्मित इत्यस्मिन् अर्थे। तुलया सम्मितं तुल्यम् इति। अत्र किमपि तथा तादृशमस्ति वा? कंपैरिजन किमपि क्रियते वा? एत् तुला मध्ये किं क्रियते? कंपैरिजन क्रियते खलु, तुलना क्रियते। तत्र इदं यत् प्रमाणकं वर्तते तदेव तत्प्रमाणकमेव अन्यदपि वस्तु वर्तते वा इति, एवं तत्र तौल्यं क्रियते। एवं वा? तुला मध्ये तादृशं किमपि तौल्यम् अत्र वर्णानां मध्ये नास्ति। अकारः यत् प्रमाणको वर्तते तत्प्रमाणकः एव इकारो वा, तत्प्रमाणक एव उकारो वा इति तादृशं तौल्यं किमपि न क्रियते अत्र। अत्र तर्हि कः तात्पर्यः तुल्यम् इति शब्दस्य इति चेत् सदृशपर्यायः, सादृश्यं। तुलया सम्मितं यद् वस्तु भवति तत् परस्परं सदृशं भवति। एवं वा?
तुलया सम्मितं यद्वस्तु तत् परस्परं किं भवति इति चेत् अन्येन वस्तुना सह सम्मितेन वस्तुना सह किं भवति तुल्यं भवति समानं भवति। अतः अत्र सादृश्यम् इति यदस्ति तदत्र अङ्गीक्रियते। अत्र सदृशपर्यायः तुल्यशब्दः, न तु अत्र तौल्यं किमपि वर्तते, तुलायोग्यं किमपि वस्तु वर्तते इति नास्ति अत्र, परन्तु अत्र सादृश्यं विवक्षितम्। तुल्यम् इति शब्दस्य को अर्थः इति चेत् सादृश्यम् इत्यर्थः। अवगतं वा? तुलाशब्दस्तु तुलया सम्मितम् इत्यस्मिन् अर्थे सिद्ध्यति, परन्तु तस्य तात्पर्यः, तस्य शब्दस्य शब्दतात्पर्यमिति पश्यामस्तर्हि तत्र सादृश्यम् अपेक्षितं भवति। तादृशस्य सादृश्यम् इति तात्पर्यस्य अत्र विवक्षा क्रियते। तुल्यशब्देन सादृश्यो विवक्षितः इति। तदनन्तरम् आस्यं, तुल्य आस्यम्। आस्यम् इत्यस्य को अर्थः? अस्यते असुक्षेपणे, क्षिप्यते अन्नम् अनेन इति आस्यम्। यत् मुखं वर्तते तत् किं करोति? अन्नं क्षिपति खलु, बहिः न जठरे, जठरदेशं प्रति अन्नं क्षिपति। अतः आस्यम् इति तस्य नाम। मुखस्य आस्यम् इति शब्दः, मुखम् इति यद् वर्तते तस्य आस्यम् इति अपरं नाम। किं करोति अत्र आस्यम् इति चेत् क्षिप्यते अन्नम् अनेन इति आस्यम्। अन्नं क्षिपति, अतः आस्यम् इत्युक्ते मुखम् आस्यशब्देन विवक्षितम्। मुखं समानं यस्य इति चेत् सर्वेषां मुखं समानमेव भवति खलु वर्णानां। क च ट त प इति एतेषां सर्वेषामपि वर्णानां मुखं समानं खलु, भिन्नं भिन्नं वा? एकस्य स्थानं मुखम्, अपरस्य स्थानं जठरम्, अपरस्य स्थानं बाहु, अपरस्य स्थानं पादौ इति एवमस्ति वा? क च ट त प न सर्वेषां मुखमेव स्थानं खलु। तर्हि सर्वेषां वर्णानां क च ट त प नामपि सवर्णसंज्ञा प्राप्नोति। यदि मुखम् आस्यम् इति पदेन मुखं विवक्षते चेत् मुखं तु क च ट त प नाम समानमेव, तेषामपि सवर्णसंज्ञा प्राप्नोति, न च इष्यते। क ख ग घ ङ इति एतेषां सवर्णसंज्ञा इष्यते, क च ट त प एतेषाम् इष्यते वा? इष्यते। ग ख ग घ ङ इति एतेषाम् इष्यते, क च ट त प इति एतेषाम् इष्यते वा सवर्णसंज्ञा? न, सवर्णसंज्ञा नास्ति। न। अतः क च ट त प इति वर्गप्रथमानाम् अन्यवर्गाणां तत्र विद्यमानानां प्रथमवर्णानां सवर्णसंज्ञा नेष्यते, वर्गीयाणां तु इष्यते। वर्गे परस्परं वर्णानां सवर्णसंज्ञा इष्यते, परन्तु अन्यवर्गस्य वर्णेन सह अस्य वर्गस्य अन्यवर्गस्य इष्यते वा इति चेत् न इष्यते, परन्तु तत्रापि प्राप्नोति। कुतः? आस्यं मुखम्, आस्यम् इति शब्दस्य मुखम् इत्यर्थः। अतः तद्वारणार्थं किं करोति सूत्रकारः इति चेत् तत्र आस्यम् इति अस्ति, परन्तु आस्यम् इत्यस्य मुखमेव न, अपि तु आस्ये भवम् आस्यम् इति शरीरावयवात् यत् इति सूत्रं वर्तते। शरीरावयवाद् यत् इति एकं सूत्रं वर्तते। तस्मात् सूत्रात् यत् इति प्रत्ययः भवति। आस्ये भवम्, तत्र भवः इत्यस्मिन् अधिकारे, तत्र भवः इत्यस्मिन् अधिकारे आस्ये भवम् आस्यम् इत्युक्ते यकारः पुनः यत् इति प्रत्ययः पुनः भवति, पूर्वस्य यकारस्य लोपः भवति, द्वितीयः यकारः तत्र समाविष्टो भवति। आस्य प्लस् य इति एवं स्थितिः। यकारस्य लोपो भवति, आदिमस्य यकारस्य लोपः भवति, द्वितीयः यकारः तत्र समाविष्टो भवति, आस्यम् इत्येव रूपं, परन्तु अर्थः भिन्नः।
पूर्वम् आस्यम् इत्यस्य मुखम् इत्यर्थः आसीत्, इदानीं मुखे भवम् इत्यर्थः। मुख में होने वाला ये अर्थ हो। पहला शब्द आस्य शब्द का मुख, ये इतना ही अर्थ था। इदानीं तत्र भवः, मुख में होने वाला, ये अर्थ आएगा आस्य भवम् इस शब्द का। इदानीम् आस्य शब्दस्य लौकिकशब्दस्तावत् मुखं, परन्तु इदानीं यत्प्रत्ययान्तः निपात्यते अथवा यत्प्रत्ययान्तः निष्पद्यते आस्य भवम् आस्यं, तस्य को अर्थः इति चेत् आस्य भवं ताल्वादिस्थानम् इत्यर्थः। इदानीं ताल्वादिस्थानं प्रयत्नश्च इति एतद्वयं यस्य तुल्यं भवति तस्य सवर्णसंज्ञा भवति इति सूत्रार्थः सम्पद्यते। अवगतं वा? तुल्यशब्दस्य सदृशम् इत्यर्थः, आस्यशब्दस्य आस्ये भवम् आस्यं ताल्वादिस्थानम् इत्यर्थः। इदानीं वृत्तिं पश्यामः। वृत्तिः का वृत्तिः अस्य? तुल्यशब्दः सदृशपर्यायः, आस्ये भवम् आस्यं ताल्वादिस्थानम्। किमर्थमुक्तम् एतत्? तुल्यशब्दस्य तुलया संमितम् इति यदि अङ्गीक्रियते तर्हि अत्र तौल्यं किमपि न क्रियते खलु, कंपैरिजन् किमपि कस्यापि वर्णस्य न क्रियते। अतः तुल्यशब्दस्य अत्र किं तात्पर्यम् इति कश्चन पृच्छेत्। अतः तम् आदौ विवृणोति। अत्र तुल्यशब्दः सदृशपर्यायः, तुल्यशब्दस्य सदृशपर्यायत्वेन व्याख्यानं करणीयम्। अत्र तौल्यं किमपि न क्रियते, तुलना कस्यापि न क्रियते इति कारणेन तुल्यशब्दः सदृशपर्यायो ग्राह्यः। आस्ये भवम् आस्यं, न तु साक्षात् आस्यं। यदि साक्षात् आस्यं स्वीक्रियते तर्हि महान् दोषः भवति। आस्ये भवं यत् स्थानादिकं ताल्वादिस्थानादिकं तस्य ग्रहणम् अत्र कर्तव्यम्। आस्ये भवम् आस्यं ताल्वादिस्थानं। प्रयतनं प्रयत्नः, प्रकर्षः यत्नः प्रयत्नः। सः कः भवति इति चेत् स्पृष्टतादिः, स्पृष्टता, ईशस्पृष्टता, विवृतता, संवृतता इति आभ्यन्तरप्रयत्नाः ये भवन्ति ते तावत् प्रयत्नशब्देन गृह्यन्ते। एते सर्वे के भवन्ति? स्पृष्टता, ईशस्पृष्टता इत्यादि। इत्युक्ते ते वर्णानां गुणः भवति, वर्णगुणः अयं। स्पृष्टता इति वर्णस्य गुणः, ईशस्पृष्टता वर्णस्य गुणः। महोदय, आस्य शब्द का आस्य भवम के बिना सिर्फ आस्य रखेंगे तो उसमें से महान दोष कैसे महान दोष होगा? वो एक बार फिर वो महान दोष ये है कि तुल्यम आस्यम यस्य, समान है मुख जिसका, तो मुख तो समान है सभी वर्णों का, है ना? सभी वर्ण मुख से ही उच्चारित होते हैं। कुछ वर्ण अरे अगर समान कहते हैं तो अगर सारे ही वर्ण मुख से ही उच्चारित हों तो फिर तो ये कहना ही बनता नहीं है, क्योंकि सभी के स्थान मुख ही है। तो ये यहाँ से ये देखना पड़ेगा, कुछ मुख से बोले जाते हैं, कुछ नासिका से। तो आप थोड़ा सा ये विशेषण लगा सकते हैं कि समान है, समान है मुख जिनका, उन वर्णों को आप सवर्ण संज्ञा, उन वर्णों को परस्पर सवर्ण संज्ञा होती। तो ऐसे कहेंगे तो ककार, चकार, टकार, तकार, पकार, ये सारे जितने भी अन्य अन्य वर्ग के व्यंजन हैं वो सारे वर्ण जो है परस्पर सवर्ण संज्ञा के भाजन हो जाएंगे। क्यों? क्योंकि उन सबके स्थान जो है वो मुख है ना, मुख समान है इनका। हम तो चाहते नहीं है कि वर्ग के अन्य अन्य वर्गों के साथ दूसरे दूसरे वर्गों का सवर्ण संज्ञा हो। हम यही चाहते हैं कि एक वर्ग के अंदर जितने भी वर्ण हैं क ख ग घ ङ, तो उस वर्ग के उस वर्गीय व्यंजनों के साथ ही सवर्ण संज्ञा हो, दूसरे वर्ग के वर्गीय व्यंजनों के साथ सवर्ण संज्ञा ना हो। ये चाहते हैं हम लोग।
हाँ तो इस कारण आस्य शब्द से हम सिर्फ मुख ना लेकर आस्य भवम आस्यम, हाँ तो तालवादी स्थान कह देते हैं। तो तालवादी स्थान जिनका समान हो, हाँ हाँ, और प्रयत्न भी समान हो। हाँ अब जो है तो कवर्ग के वर्ण जितने भी है क ख ग घ ङ, इन सबके स्थान समान है। आस्ते भवम यत् स्थानम तत् समानम। तत्र यः प्रयत्नः आभ्यन्तर प्रयत्नः सोऽपि समानः। इदानीं सवर्णसंज्ञा अनयोः भवति, परस्परं भवति। नो चेत् अन्यवर्णानामपि अन्यवर्गस्य वर्णानामपि अन्येन वर्गीयव्यञ्जनेन सह तत्र सवर्णसंज्ञा प्राप्नुयात्, दोषाय भवति। तद्दोषवारणार्थम् अत्र आस्ये भवम् आस्य एवम्। इदानीं प्रयत्नः स्पृष्टप्रयत्न, स्पृष्टता, ईशस्पृष्टता, विवृतता, संवृतता इति एते ये प्रयत्नाः सन्ति, तेषाम् अत्र प्रयत्नशब्देन ग्रहणम्। तुल्यास्य प्रयत्नं सवर्णं, कौमुदी यदि स्मर्यते, सर्वे कौमुदीमपि पठितवन्तः स्युः। अत्र तुल्यास्य प्रयत्नम् इति सूत्रं प्रायेण श्रुतं स्यात्। तत्र को अर्थः तत्र विव्रियते इति चेत् ताल्वादिस्थानम् आभ्यन्तरप्रयत्नः इति एतद्वयं यस्य येन तुल्यं तत् मिथः सवर्णसंज्ञा स्यात् इति तत्र वृत्तिः प्रदर्शिता खलु कौमुदीकारैः दीक्षितैः। ताल्वादिस्थानम् आभ्यन्तरप्रयत्नः इति एतद्वयम् इति। परन्तु अत्र कथं वर्ण्यते इति पश्यन्तु। तुल्यः आस्ये प्रयत्नः यस्य इति बहुव्रीहिः प्रदर्श्यते। तुल्यः आस्ये प्रयत्नः यस्य वर्णस्य येन वर्णेन सह सः समानजातीयं प्रति सवर्णसंज्ञो भवति इति वृत्तिः अत्र। तुल्यः आस्ये प्रयत्नः समानः अथवा सदृशः आस्ये प्रयत्नः यस्य ताल्वादिषु स्थानेषु प्रयत्नः समानः यस्य वर्णस्य येन वर्णेन सह भवति सः समानजातीयं प्रति, मिथः इति कौमुदी मध्ये प्रदर्शितं तदेव, समानजातीयं प्रति परस्परं किं भवति, सवर्णसंज्ञो भवति। अवगतं वा? आस्ये येषां प्रयत्नः, आस्यम् इत्युक्ते ताल्वादिस्थानं, तत्र ताल्वादिषु स्थानेषु प्रयत्नः येषां समानः वर्तते। ते वर्णाः येन वर्णेन येषां समानता अथवा तुल्यता भवति, तेन वर्णेन सह समानजातीयं प्रति, अन्यवर्णं प्रति न, तद्वर्णं प्रत्येव किं भवति, सवर्णसंज्ञको भवति। इदानीं ककारः सवर्णः कं प्रति, खकारं प्रति, गकारं प्रति, घकारं प्रति, ङकारं प्रति। अवगतं वा? समानजातीयं प्रति सवर्णः, असमानजातीयं प्रति न। कवर्गवर्णाः, कवर्गीयवर्णाः सन्ति, एते क ख ग घ ङ इति। एतेषां स्थानं किं, कण्ठः, अकुह विसर्जनीयानां कण्ठः इति उक्तत्वात् तत्र कवर्गस्य स्थानं कण्ठः। तस्मिन् स्थाने, तस्मिन् कण्ठे आस्ये प्रयत्नः समानः वर्तते। केषां, तत्र उच्चार्यमाणानां वर्णानां, क ख ग घ ङ इति एतेषाम्। आस्ये कण्ठे प्रयत्नः समानः। आभ्यन्तरप्रयत्नः कः, अत्र वर्गीयव्यञ्जनानाम् आभ्यन्तरप्रयत्नः कः, स्पृष्टप्रयत्नः। तत्र स्पृष्टप्रयत्नः आभ्यन्तरप्रयत्नः। क इत्यत्र ख ग घ ङ इति एतेषां वर्णानां सर्वेषामपि प्रयत्नः कः, स्पृष्टप्रयत्नः। तत्र
स्थाने येषां समानः प्रयत्नः, स्थाने येषां तुल्यः प्रयत्नः, तस्य वर्णस्य येन वर्णेन सह तौल्यं क्रियते, समानता तत्र परिशील्यते, तत्र सः वर्णः तेन समानजातीयं प्रति, समानजातीयं वर्णं प्रति किं भवति, सवर्णसंज्ञको भवति। क इति वर्णस्य यः प्रयत्नः स एव प्रयत्नः ख इति वर्णस्यापि, उभयोरपि स्थानं समानम्, अतः सवर्णसंज्ञकः भवति। कः? ककारोऽपि खकारोऽपि। कं प्रति सवर्णः इति चेत् खकारं प्रति ककारं प्रति च। अवगतं वा? एवं च तुल्यः आस्ये प्रयत्नः यस्य वर्णस्य येन वर्णेन सह सः समानजातीयं प्रति सवर्णसंज्ञो भवति इति वृत्तिः। इदानीं तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रस्य वृत्तिं विवृण्वता अत्र आचार्येण किं कृतं? तुल्यः आस्ये प्रयत्नः इति उक्तं। येषां प्रयत्नः समानः इति उच्यते अत्र, खलु? ताल्वादिषु स्थानेषु येषां प्रयत्नः समानः इति उच्यते। ताल्वादि स्थानं समानम् इति उच्यते वा? अस्ति वा तथा? अस्ति वा? आस्ये प्रयत्नः, आस्ये प्रयत्नः इति उच्यते। यस्य आस्यं प्रयत्नः च तुल्यम् इति सूत्रार्थः स्यात् खलु? जिनके स्थान भी समान हो और प्रयत्न भी समान हो, यही तो अपेक्षित है ना। परंतु सूत्र का वृत्तिकार क्या कह रहे हैं? ये कह रहे हैं कि जिनके स्थान में प्रयत्न समान हो। समानता कहाँ देख रहे हैं? ये देख रहे हैं प्रयत्न में। स्थान में समानता नहीं देखा जा रहा है ना। येषां स्थाने अथवा आस्ये प्रयत्नः समानः। तौल्यं कुत्र परिशील्यते? प्रयत्ने परिशील्यते। प्रयत्नविषये परिशीलनं तौल्यस्य। आस्ये तौल्यं स्वीक्रियते वा? समानं स्थानमपि स्यात् इति अङ्गीक्रियते वा अथवा अत्र न परिशील्यते। अत्र स्थान समान हो ये नहीं बताया जा रहा। यहाँ तो इतना ही कह रहे हैं कि जिनके स्थान में प्रयत्न समान हो। इसका क्या तात्पर्य है कि एक ऐसा व्याख्यान है, इसके ऊपर हम चर्चा करें। अत्र समास विवेचनम्। अत्र द्विविध समासः संभाव्यते। अस्मिन् तुल्यास्य प्रयत्नम् इत्यस्मिन् पदे एकस्तावत् द्वन्द्वगर्भो बहुव्रीहि समासः। तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रे तुल्यास्य प्रयत्नम् इति पदम् एकं। तत्र कः समासः इति चेत् द्वन्द्वगर्भो बहुव्रीहिः। कथं विग्रहवाक्यं तस्य? आस्यञ्च प्रयत्नश्च आस्य प्रयत्नौ तौ तुल्यौ यस्य तत् तुल्यास्य प्रयत्नम्। आस्यञ्च प्रयत्नः च इति आस्य प्रयत्नौ द्वन्द्व समासः। तौ तुल्यौ यस्य, एतौ तुल्यौ, एतौ समानौ, यस्य तत् तुल्यास्य प्रयत्नम् इत्युक्ते तुल्यम् इति पदम् उभाभ्याम् अन्वयं प्राप्नोति खलु। स्थानमपि समानं स्यात्, प्रयत्नोपि समानः स्यात्। द्वन्द्वगर्भ बहुव्रीहि समासे किं भवति? तुल्यं किं किं स्यात् इति चेत् आस्यमपि प्रयत्नोपि। आस्यञ्च प्रयत्नश्च आस्य प्रयत्नौ तौ तुल्यौ यस्य, एतौ तुल्यौ यस्य तत् तुल्यस्य प्रयत्नम् इत्युक्ते स्थानमपि समानं स्यात्, प्रयत्नोपि समानः स्यात्। तदा किं भवति? सवर्णसंज्ञा भवति इति सूत्रार्थः। द्वन्द्वगर्भ बहुव्रीहि समासे।
अयं समासः कौमुदी मध्ये अङ्गीकृतः, अतः ताल्वादिस्थानम् आभ्यन्तरप्रयत्नः च एतद्वयं यस्य येन तुल्यम् इति उक्तं तत्र। कौमुदीकाराः दीक्षिताः किं कुर्वन्ति इति चेत् अस्य समासस्य आश्रयणं कुर्वन्ति, द्वन्द्वगर्भबहुव्रीहि समासस्य तत्र आश्रयणं कुर्वन्ति। अतः तत्र व्याख्यानं कथं कृतं तैः इति चेत् ताल्वादिस्थानम् आभ्यन्तरप्रयत्नः च द्वन्द्वं निर्दिश्य तदनन्तरम् इति एतद्वयं यस्य येन तुल्यम् इति द्वन्द्वगर्भबहुव्रीहि समासम् आश्रयन्ति। अत्र काशिकाकाराः कथम् आश्रयन्ति इति चेत् द्वन्द्वगर्भबहुव्रीहि समासम् अनाश्रित्य त्रिपदबहुव्रीहिम् आश्रयन्ति इति। त्रिपदबहुव्रीहिः कथं भवति? तुल्यः आस्ये प्रयत्नः यस्य, तुल्यः आस्ये प्रयत्नः यस्य इति तुल्यास्य प्रयत्नम् इति त्रिपदबहुव्रीहिम् आश्रयन्ति। एवं किमर्थं कुर्वन्ति? किमर्थं द्वन्द्वगर्भबहुव्रीहेः अनाश्रयणं काशिकाकारेण कृतम् इति पश्यामः। एतत् उभयम् अवगतं वा? कथं समासस्य दैविध्यं, समासस्य सम्भवः कथम् इति अवगतं वा? द्विविधसमासस्य अत्र सम्भावना वर्तते। एकस्तावत् द्वन्द्वगर्भबहुव्रीहि समासः, अपरस्तावत् त्रिपदबहुव्रीहिः। त्रिपदबहुव्रीहिः श्रुतं स्यात् पूर्वं, श्रुतं वा? न श्रुतं वा? तत्र बहुव्रीहिसमासस्य अयं प्रकारः वर्तते, प्रभेदः वर्तते, यत्र सामान्यतया द्वन्द्वसमासं विहाय अस्माभिः किं किं दृष्टम् इति चेत् पदद्वयानां समसनं दृष्टम्। अत्र त्रयाणां पदानां समसनं, पदद्वयस्य समसनं तु सर्वत्र श्रूयते। राजपुरुषः, लम्बोदरः, सर्वत्र लोके प्रचलितः अस्ति वा महोदय? लोके प्रचलितः सर्वत्र अस्ति। तत्र सूत्रं किं? बहुव्रीहि समासविधायकं सूत्रं किं स्मर्यते वा? अनेकम् अन्यपदार्थे। सत्यम्। अनेकम् अन्यपदार्थे, अनेकं सुबन्तं समस्यते अन्यपदार्थे वर्तमानम् इति उच्यते तत्र। अनेकम् इत्युच्यते तत्र। तत्र समासविधायकं सूत्रं किं वदति? अनेकं सुबन्तं अन्यपदार्थे वर्तमानं समस्यते, बहुव्रीहिश्च समासो भवति इति। तत्र प्रारम्भ एव समासस्य अनेकेषु पदेषु भवति। नाम समसनं द्वयोः न भवति, अपि तु बहूनामपि तत्र सम्भवः, यदि सम्भवश्चेदस्ति तर्हि बहूनाम् अनेकं सुबन्तम् इति उच्यते। अस्य उदाहरणम् अत्र द्रष्टुं शक्यते। अनेकं सुबन्तम् एकस्मिन्नेव काले समस्यन्ते। अत्र द्वयोः समसनं कृत्वा समस्तं पदं निर्मीयमिति किमपि नियमः नास्ति। साक्षादेव त्रयाणामपि पदानां समासः कर्तुं शक्यते। अनेकं सुबन्तम् अन्यपदार्थे वर्तमानं समस्यते, बहुव्रीहिश्च समासः। तुल्यः आस्ये प्रयत्नः। अत्र व्यधिकरणसमासोऽपि वर्तते, व्यधिकरणबहुव्रीहिरपि वर्तते। अत्र सप्तम्यन्तम् एकं श्रूयते खलु। कण्ठे कालः यस्य इति कण्ठे कालः श्रुतं स्यात्, चक्रपाणिः इति वत्। अत्र तुल्यशब्दस्य विभक्ति का अस्ति? प्रथमा तुल्यः एवम् अस्ति वा? तुल्यः आस्ये प्रयत्नः। तुल्यः प्रयत्नः कुत्र? आस्ये। तुल्यः आस्ये प्रयत्नः इति। एवं च त्रिपदबहुव्रीहिरपि सम्भाव्यते, एवमेव द्वन्द्वगर्भबहुव्रीहिरपि। अत्र वृत्तिकारः, काशिकावृत्तिकारः किमर्थं त्रिपदबहुव्रीहिम् आश्रयति, किमर्थं द्वन्द्वगर्भबहुव्रीहिम् अनाश्रयति इति कारणं पश्यामः। द्वन्द्वगर्भो बहुव्रीहिः। अस्मिन् पक्षे सूत्रार्थः किं भवति? सूत्रार्थः कथं भवति इति चेत् आस्यञ्च प्रयत्नश्च
आस्य प्रयत्नो तौ तुल्यो यस्य तत् तुल्यास्य प्रयत्नम्। अस्मिन् पक्षे ताल्वादिना स्थानेन प्रयत्नः न विशेषतः स्यात्। सत्यं सत्यं। ताल्वादि स्थानं यस्य समानं प्रयत्नश्च समानः। इदानीं किं भवति, ताल्वादि स्थानं यस्य समानं वर्तते तेषां किं भवति, सवर्णसंज्ञा भवति। प्रयत्नश्च समानः भवति चेत् तर्हि तत्रापि सवर्णसंज्ञा भवति। ताल्वादि स्थानं प्रयत्नश्च यस्य समानं भवति तस्य सवर्णसंज्ञा प्राप्नोति। अस्मिन् पक्षे ताल्वादिना स्थानेन प्रयत्नः न विशेषितः खलु। प्रयत्नः इत्युक्ते द्विविधप्रयत्नाः गृह्यन्ते, आभ्यन्तरोऽपि बाह्योऽपि। एवं वा? आस्यम् इत्युक्ते ताल्वादि स्थानं, प्रयत्नः इत्युक्ते आभ्यन्तरः बाह्यश्च, दोनों आभ्यन्तरः बाह्यश्च गृह्यते। आस्यम् इति शब्दस्य ताल्वादि स्थानम् अर्थः, प्रयत्न शब्दस्य आभ्यन्तरो बाह्यः इति उभयं गृह्यते। इदानीं प्रयत्न शब्दस्य आस्य शब्देन किमपि सम्बन्धः नास्ति, है न? तद् भिन्नं भिन्नं पदं। द्वन्द्वसमासः तथैव भवति खलु। रामः भिन्नः, कृष्णः भिन्नः, लक्ष्मणः भिन्नः, परन्तु तेषां सर्वेषां समसनं भवति, रामकृष्णलक्ष्मणाः इति। परस्परं सम्बन्धिनः एते इति वक्तुं न शक्यते। किमपि स्यात् तत्र, किमपि साजात्यं किमपि भवति, परन्तु सर्वं किमपि परस्परं महान् सम्बन्धः अपेक्षितः इति किमपि नास्ति। एवमेव अत्रापि आस्यम् इत्युक्ते ताल्वादिस्थानं, प्रयत्नः इत्युक्ते आभ्यन्तरः बाह्यः इति। परन्तु अनयोः परस्परं सम्बन्धः न अपेक्षितः, परस्परं विशेषविशेषणभावसम्बन्धः। कीदृशः प्रयत्नः इति चेत् आस्य विशिष्टः प्रयत्नः इति किमपि नास्ति, अविशेषितो भवति। अस्मिन् पक्षे ताल्वादिना स्थानेन प्रयत्नः न विशेषतः। ततश्च किं स्यात्, ककार ङकारयोः मिथः सवर्णसंज्ञा न स्यात्। किमर्थम् इति चेत् बाह्यप्रयत्नस्य भिन्नत्वात्। ताल्वादिस्थानं प्रयत्नश्च समानः, ताल्वादिस्थानं समानं ककार ङकारयोः अस्ति वा? क इत्यस्य यत् स्थानं तदेव स्थानं ङकारस्यापि, ककारस्य यत् स्थानं तदेव स्थानं ङकारस्यापि। कंठम, कंठस्थानिकः ककारः, कंठस्थानिको ङकारः, स्थानं समानं। परन्तु प्रयत्नः समानः अस्ति वा ककार ङकारयोः? अत्र प्रयत्नशब्देन द्विधः प्रयत्नो ग्राह्यः, आभ्यन्तरो बाह्यः इति उभयमपि। आभ्यन्तरप्रयत्नः समानः अस्ति, बाह्यप्रयत्नः समानः अस्ति वा ककार ङकारयोः? नास्ति। कतः कुतः? ककारस्य कंठत्वादिः बाह्यप्रयत्नः विवृतकण्ठः, ङकारस्य संवृतकण्ठः। क इत्यत्र ककारस्य उच्चारणप्रसङ्गे कंठस्तावत् विवृततां भजते, किञ्चित् एक्सपेन्शन् भवति कंठस्य। ङ इति उच्चारणसन्दर्भे कंठः संकुचितो भवति, श्रिङ्क् भवति तस्य। एवं ककार ङकारयोः बाह्यप्रयत्नस्तावत् विवृतः संवृतः इति भिन्नौ। आभ्यन्तरप्रयत्नः समानः भवतु, परन्तु अत्र ताल्वादिस्थानं समानं, प्रयत्नशब्देन उभयोर्ग्रहणं वर्तते, आभ्यन्तरस्य च बाह्यस्य च ग्रहणम् अस्ति। अत्र ककार ङकारयोः आभ्यन्तरसाम्ये सत्यपि बाह्यस्य असमानत्वात् किं न भवति,
सवर्णसंज्ञा न भवति। न भवति। हा, सवर्णसंज्ञा ककार ङकारयोरेव न भवति। एतद् कदा वारयितुं शक्यते इति चेत् यदा बाह्यप्रयत्नस्य त्यागः क्रियते, केवलस्य आभ्यन्तरप्रयत्नस्य परिग्रहः यदा क्रियते। मुखे यः प्रयत्नः सः आभ्यन्तरप्रयत्नः, मुखात् बहिर्भूतः प्रयत्नः बाह्यप्रयत्नः, एवं वा? मुख में होने वाला जो प्रयत्न है उसको हम आभ्यंतर प्रयत्न कहते हैं। मुख से बहिर्भूत जो कंठ में जो होता है, कंठ देश में या उसके नीचे उरह प्रदेश में जो होता है, उन सबको हम बाह्य प्रयत्न कहते हैं। तो वो जो बाह्य प्रयत्न है उसको अगर छोड़ दे, केवल मुख में होने वाला जो आभ्यंतर प्रयत्न है सिर्फ उसी को हम स्वीकार करें, तो ये संभव है अकार और ककार और नकार का सवर्ण संज्ञा होने में। परंतु यदि अत्र अस्मिन् सूत्रे यदि आस्य और प्रयत्न इसको हम द्वंद्व समास करेंगे तो प्रयत्न शब्द से हमें दोनों का ग्रहण करना होगा, आभ्यंतर प्रयत्न और बाह्य प्रयत्न, क्योंकि हम आस्य शब्द से जुड़े नहीं है इसको, प्रयत्न शब्द को। आस्य में होने वाला प्रयत्न ऐसा विशेषित नहीं किया हमने इसको, केवल आस्य और केवल प्रयत्न। हम प्रयत्न समान हो, प्रयत्न का मतलब हो गया दोनों प्रयत्न समान होने चाहिए, प्रयत्न और बाह्य प्रयत्न दोनों, तो दोनों समान हो और दोनों स्थान भी समान हो और दोनों प्रयत्न समान हो, तब सवर्ण संज्ञा होगा। तो ये सूत्रार्थ हो जाएगा जो अनिष्ट है। अवगतं वा? येषां प्रयत्न शब्देन उभयोरपि ग्रहणं क्रियते, आभ्यंतर प्रयत्नस्य च बाह्य प्रयत्नस्य च। इदानीं यदि प्रयत्न शब्दः स्थान शब्देन अविशेषितो भवति, कीदृशस्य प्रयत्नस्य ग्रहणम् अत्र कर्तव्यम्? आस्ये स्थितस्य प्रयत्नस्य ग्रहणं कर्तव्यम् इति आस्ये विशिष्टस्य प्रयत्न शब्दस्य ग्रहणं नास्ति। कुतः? द्वंद्व समासे परस्परम् अविशेषितमेव तिष्ठति। अवगतं वा? तेन किं भवति? वर्णानां मध्ये ते एव वर्णाः परस्परं सवर्णसंज्ञकाः भवन्ति, येषां स्थानम् उभयविधप्रयत्नं समानम्, उभयविधप्रयत्नस्य समानता यत्र भवति तत्रैव सवर्णसंज्ञा भवति इति। ककार खकारयोर्मध्ये सवर्णसंज्ञा सिद्ध्यति। कुतः? तेषां प्रयत्नसमानत्वात्। तत्रापि न स्यात्। कुतः? अल्पप्राणमहाप्राणस्य भिन्नत्वात्। अयं दोषः स्यात्। स्थानं समानम्, अल्पप्राणः महाप्राणः इति बाह्यप्रयत्नः भिन्नः खलु? अतः ककार ङकारयोरेव न, ककार खकारयोरपि सवर्णसंज्ञा न स्यात्। अल्पप्राण महाप्राण इति भेदात् बाह्यप्रयत्नस्य। अतः किं न क्रियते? द्वन्द्वगर्भबहुव्रीहेः आश्रयणं न क्रियते। किं करोति वृत्तिकारः? बहुव्रीहिसमासम् आश्रयते, त्रिपदबहुव्रीहिम् आश्रयते। त्रिपदबहुव्रीहिसमासे किं भवति? किं विग्रहवाक्यं? तुल्यः आस्ये प्रयत्नः यस्य इति तुल्यस्य प्रयत्नम्। आस्ये येषां प्रयत्नः समानः। आस्ये प्रयत्नः कः इति चेत् आभ्यन्तरप्रयत्नः। आभ्यन्तरप्रयत्नः यस्य समानो वर्तते, यस्य तुल्यं भवति, तेषां वर्णानां सवर्णसंज्ञा भवति इति। आस्ये प्रयत्नः आभ्यन्तरप्रयत्नः स्पृष्टतादिः, संवृतविवृतादयस्तु बाह्यप्रयत्नः। अवगतं वा? त्रिपदबहुव्रीहिसमासस्य आश्रयणे सति आस्ये प्रयत्नः इति कृत्वा तत्र प्रयत्नः आस्येन विशेषितो भवति। आस्ये स्थितो प्रयत्नः इति आस्य प्रयत्नः। तुल्यास्य प्रयत्नः इत्यत्र त्रिपदबहुव्रीहिसमासे आश्रिते किं भवति?
प्रयत्नशब्दस्तावत् आसविशिष्टो भवति। एवं च आभ्यन्तरप्रयत्नस्यैव सङ्ग्रहः भवति, बाह्यप्रयत्नस्य त्यागः क्रियते। अवगतं वा? अवगतम्। त्रिपदबहुव्रीहिसमासे ताल्वादिस्थानेन प्रयत्नः विशेषितः भवति। ताल्वादिस्थानेन आस्ये इति सप्तम्यन्तेन प्रयत्नः विशेषितः भवति। तेन बाह्यप्रयत्नभेदे सत्यपि आभ्यन्तरप्रयत्नगततुल्यताम् आश्रित्य ककारङकारयोः सवर्णसंज्ञा सिद्ध्यति। अवगतं वा? एतदर्थम् अनेन किं कृतम् इति चेत् वृत्तिकारेण त्रिपदबहुव्रीहेः आश्रयणं कृतम्। इदानीं शङ्का भवति, अरे इदानीम् आस्यं समानं नापेक्षितं वा? प्रयत्नः समानः भवति चेत् अलं वा? सवर्णसंज्ञाविधानसूत्रं किम् अपेक्षते इति चेत् येषाम् आभ्यन्तरप्रयत्नः समानो भवति तर्हि तेषां परस्परं सवर्णसंज्ञा भवति इति वदति। तर्हि को अर्थः? स्पृष्टप्रयत्नः यस्य समानं भवति तर्हि सर्वेषां स्पृष्टप्रयत्नानां सवर्णसंज्ञा सिद्ध्यति इति कारणेन वर्गीयाणां सर्वेषामपि सवर्णसंज्ञा भवति। क इत्यस्य ठकारेण सह, च इत्यस्य टकारेण सह, ट इत्यस्य पकारेण सह इति सर्वेषाम् आभ्यन्तरप्रयत्नः समानः इति कृत्वा अरे महान् दोषः इति कश्चन पृच्छेत्। अस्ति वा एवम्? इदानीं वृत्तिकारेण किं कृतम्? आस्ये येषां प्रयत्नः समानः इति कृत्वा तौल्यं प्रयत्नेन विशेषितं, न तु आस्ये। आस्य शब्देन सह तौल्यं किमपि न चर्च्यते। आस्य पदं तावत् प्रयत्नविशेषणार्थं प्रयत्नस्य विशेषकरूपेण अत्र उपन्यस्तं। प्रयत्नशब्दं विशिनष्टि आस्यपदं। तत्र तौल्यम् आस्ये किमपि नास्ति। येषां स्थानमपि समानं, प्रयत्नोऽपि समानः इति एवम् अपेक्षितम्। स्थानमपि समानं, प्रयत्नोऽपि समानः। आस्ये भवं यत् आभ्यन्तरप्रयत्नः सोऽपि समानः स्यात् इति एवं सूत्रार्थः अपेक्षते। परन्तु केवलस्य प्रयत्नसमानस्य सवर्णसंज्ञा भवति। इदानीम् अयमपि दोषः त्रिपदबहुव्रीहिसमासस्य आश्रयेण। तत् कथं निवारयति इति पश्यामः। त्रिपदबहुव्रीहि तुल्यः आस्ये प्रयत्नः यस्य इति यदा समासः, तदा तुल्यत्वेन प्रयत्नः विशेषितो भवति, न तु आस्यम्। तेन स्थानभिन्नानाम् अपि प्रयत्नतुल्यानां क च ट त पानां सवर्णसंज्ञा प्राप्नोति। एवं वा? दोषः अवगतो वा? अवगतम्। तस्य समाधानं क्रियते लौकिकेन न्यायेन। नैष दोषः। कथं? देवदत्तयज्ञदत्तयोः तुल्यं कांस्यपात्र्यां भोजनम् इति एकं वाक्यं। देवदत्तयज्ञदत्तयोः तुल्यं कांस्यपात्र्यां भोजनम्। अत्र किं तौल्यं? भोजनं तुल्यं। तुल्यता कुत्र चर्च्यते इति चेत् भोजने। अनयोः तुल्यं कांस्यपात्र्यां भोजनम् इति उच्यते। भोजनं समानम। इन दोनों का कांस्य पात्र में भोजन जो है वो समान है। देवदत्त और यज्ञदत्तों का जो भोजन है, जो कांस्य पात्र में जो भोजन है वो समान है इति उच्यते। देवदत्त यज्ञदत्तयोः कांस्यपात्रां तुल्यं भोजनम् इति उच्यते। तत् इत्युक्ते कांस्यपात्री अपि तयोः तुल्यम् इति गम्यते। भोजनं समानमस्ति, तेनैव सह कांस्यपात्री अपि समानमेव इति। एकं निमिषम्। ನಮ್ದಾ ಈ ಕಡೆ ಹೌದಾ? ಇಲ್ಲಿ ಇಟ್ಬಿಡಿ ಸರ್, ಇಲ್ಲಿ ಪ್ಯಾಸೇಜ್ ಅಲ್ಲಿ ಇಟ್ಬಿಡಿ. ಹರಿ ಓಂ. ಶ್ರೂಯತೆ ವಾ? हाँ, श्रूयते।
देवदत्तयज्ञदत्तयोः भोजनं समानम् इति एतावत् नोच्यते। अत्र कांस्यपात्र्यां भोजनम् इति उच्यते। तत्र कांस्यपात्री अपि अनयोः समानम् इति गम्यते। भोजनं तु समानम् इति तु वाच्यार्थः। तत्र गम्यार्थः कः इति चेत् कांस्यपात्री अपि अनयोः समानम् इति। एवम् अत्रापि अत्र कथं भवति? प्रयत्नः समानः। कुत्र? आस्ये इति उच्यते। आस्ये प्रयत्नः समानः इति उक्ते आस्यमपि समानम् इति तु गम्यते। अवगतं वा? शङ्का का आसीत् इति चेत् यदि तुल्यशब्दस्य केवलं प्रयत्नशब्देन सम्बन्धः अस्ति चेत् तर्हि तुल्यशब्दस्य आस्ये शब्देन असम्बन्धात् स्थानभिन्नानां प्रयत्नसमानानाम् अपि सवर्णसंज्ञा स्यात् इति आक्षेपः कृतः इति शङ्का अस्ति। इदानीं कथं वार्यते इति चेत् आस्ये प्रयत्नः समानः इति उक्ते केवलं प्रयत्नः समानः इत्येव न, अपि तु आस्यमपि समानम् इति तु गम्यते एव। कथम् इति चेत् लौकिकोदाहरणं दर्शयति। देवदत्तयज्ञदत्तयोः तुल्यं कांस्यपात्र्यां भोजनम् इति उच्यते। भोजनं समानम् इति तु वाक्यार्थः एव, परन्तु तत्र गम्यार्थः कः इति चेत् कांस्यपात्री अपि समानम्। इसका जैसा कांस्य पात्र है उसका भी वैसे ही कांस्य पात्र है। दोनों का समान कांस्य पात्र में समान तरह के भोजन, ये गम्य होता। तो एवं आस्यमपि समानं प्रयत्नोपि समानः इति तु गम्यार्थः। अवगतं वा? अवगतं वा? कांस्य मतलब कापर वेसल, ब्रॉन्ज ब्रॉन्ज ब्रॉन्ज। हाँ, कंचु इति किल महोदय? हाँ, सत्यं सत्यं सत्यं। स एवं च देवदत्तयज्ञदत्तयोः तुल्यं कांस्यपात्र्यां भोजनम् इति लौकिकेन न्यायेन आस्यमपि विशेषितं तुल्यशब्देन इति दर्शयति। अवगतं वा? एवं च स्थानमपि समानं स्यात्, स्थाने यः प्रयत्नः सोऽपि समानः स्यात्। तदा किं भवति? सवर्णसंज्ञा भवति। अवगतं वा? वृत्तिमेकवारं पुनः पश्यामः। तुल्यः आस्ये प्रयत्नः यस्य वर्णस्य येन वर्णेन सह सः समानजातीयं प्रति सवर्णसंज्ञो भवति। तुल्यः आस्ये प्रयत्नः, तुल्यः आस्ये प्रयत्नः, आस्यमपि तुल्यम् इति तु अर्थात् अवगम्यते तात्पर्यतः। आस्ये प्रयत्नः इत्यस्य सप्तम्यन्तेन आस्येन, आस्य इति शब्देन प्रयत्नः विशेषितः, अतः आभ्यन्तरप्रयत्नो गृह्यते। तुल्यः आस्ये भवः प्रयत्नः इत्युक्ते आभ्यन्तरप्रयत्नः यस्य वर्णस्य येन वर्णेन सह भवति सः समानजातीयं वर्णं प्रति किं भवति? सवर्णसंज्ञको भवति। अवगतं वा? सूत्रार्थः अवगतो वा? अस्तु अस्तु। इदानीं तत्र कौमुदी मध्ये कथमस्ति, अत्र कथमस्ति इति पश्यामः। कौमुदीकाराः ये दीक्षिताः सन्ति ते स्थानमपि समानम् इति तु अपेक्षन्ते। ते स्थानमपि समानम् इति एतद् सूत्राक्षरैः एव स्यात् तस्य लाभः इति कृत्वा ते किं कुर्वन्ति? ताल्वादिस्थानम् आभ्यन्तरप्रयत्नश्च इति एतद्वयं यस्य येन तुल्यं तत् मिथः सवर्णसंज्ञः स्यात् इति सूत्रार्थं वर्णयन्ति सिद्धान्तकौमुदी मध्ये। काशिकावृत्तिकाराः कथं वर्णयन्ति? तुल्यः आस्ये प्रयत्नो यस्य वर्णस्य येन वर्णेन सह समानजातीयं प्रति सवर्णसंज्ञो भवति इति वर्णयन्ति। अनयोर्
मध्ये भेदः कः इति चेत् अत्र काशिकावृत्तिकाराः त्रिपदबहुव्रीहि समासम् आश्रयन्ति, कौमुदीकाराः द्वन्द्वगर्भबहुव्रीहि समासम् आश्रयन्ति। अत्र तेषां तथा आश्रयणे कः अभिप्रायः इति चेत् स्थानं समानम् इति लौकिकन्यायं विना अपि यथा स्यात् तेषां ग्रहणम् इति। तत्र आभ्यन्तरप्रयत्नः इति लाभः कथं सिद्ध्यति तेषाम् इति चेत् व्याख्यानेन। द्वंद्वगर्भ बहुव्रीहि समास उपयोग करने के समय आभ्यंतर प्रयत्न स्पेसिफिकली मेंशन कर रहे हैं ना कौमुदीकार। तो उन्होंने कौमुदीकाराः कथं कुर्वन्ति, आभ्यंतर प्रयत्नः इति आभ्यंतर शब्द विशिष्टं प्रयत्न शब्दं निर्दिशन्ति व्याख्यानेन। अत्र कथम् इति चेत् आस्ये प्रयत्नः इति उच्यते, तेन आभ्यंतर प्रयत्न एव भवति ग्रहणम्। स्थानसाम्यं कथम् इति चेत् लौकिकन्यायदृष्टान्तं दर्शयन्ति। लौकिकेन न्यायेन आस्यमपि समानम् इति दर्शयन्ति इति साधयन्ति। ते पुनः कौमुदीकाराः ते कथं कुर्वन्ति, स्थानं समानं स्यात्, प्रयत्नोऽपि समानः स्यात्। अत्र प्रयत्नः कः इति चेत् आभ्यन्तरप्रयत्नः एव, न तु बाह्यप्रयत्नः इति। तत्र व्याख्यानं करणीयं भवति। अत्र प्रयत्नशब्देन आभ्यन्तरप्रयत्नः ग्राह्यः, न तु बाह्यप्रयत्नः। अवगतं वा? एवं च त्रिपदबहुव्रीहि समासः काशिकाकाराणां, द्वन्द्वगर्भबहुव्रीहि समासः कौमुदीकाराणां। परस्परं यस्य येन तुल्यम् अस्ति तत् समानजातीयं प्रति सवर्णसंज्ञातो अस्ति। कं प्रति सवर्णसंज्ञः इति चेत् समानजातीयं प्रति इति वदन्ति। अमुमेव अर्थं ते मिथः इति कुर्वन्ति। यस्य येन तुल्यं तत् मिथः इति समानजातीयं प्रति इति शब्दस्य स्थाने मिथः इति शब्दप्रयोगं कुर्वन्ति। अन्यत् सर्वं समानम् अनयोः। अवगतं वा? एवं च समासस्य आश्रयणभेदेन द्विविधसमासस्य उल्लेखात् अत्र एकस्य समासस्य आश्रयणम् एते कुर्वन्ति, अपरस्य आश्रयणम् अन्ये कुर्वन्ति। अथवा इदानीम् अग्रे पठामः। एवम् अवगतम् अस्माभिः किं किम् इति चेत् येषाम् आस्ये मुखे अथवा ताल्वादिस्थानेषु येषाम् प्रयत्नः आभ्यन्तरप्रयत्नः येषां वर्णानां समानः भवति, ते परस्परं किं भवन्ति, सवर्णसंज्ञकाः भवन्ति। इदानीं चत्वारः आभ्यन्तरप्रयत्नः, आस्ये प्रयत्नः इत्युक्तम्। आस्ये प्रयत्नः इत्युक्तं सः प्रयत्नः कीदृशः भवति इति चेत् चत्वारः आभ्यन्तराः प्रयत्नाः सवर्णसंज्ञायाम् आश्रियन्ते। वृत्तिं पठन् तत्र स्पृष्टता, ईषत् स्पृष्टता, संवृतता, विवृतता च इति एते चत्वारः आभ्यन्तरप्रयत्नाः। सर्वे जानन्ति इति मन्ये स्पृष्टता ईषत् स्पृष्टता कथं भवति इति। प्रयत्नभेदः जानन्ति वा? आम् आम्। तत्र स्पृष्टता इत्युक्ते खादयोमावसानाः स्पर्शाः स्पृष्टं प्रयतनं स्पर्शानां। तत्र स्पर्शवर्णाः कथं भवन्ति इति चेत् जिह्वा तत्तत्स्थानं सम्पूर्णतया अभिहन्ति। जिह्वाभिहननं सम्यक् भवति। स्पृष्ट्वा स्पृष्ट्वा शब्दानाम् उच्चारणं भवति। जिह्वास्पर्शः सम्यक् भवति। तत्र उदाहरणार्थं च, ट, त, प इति एते वर्णाः ये सन्ति तस्य उच्चारणसन्दर्भे जिह्वां पश्यन्तु। जिह्वा कुत्र गच्छति इति चेत् जिह्वा तत्तत्स्थानं सम्यक् अभिहन्ति। च इति उच्चारणसन्दर्भे चकारः साक्षात् तत्स्थानं गत्वा अभिहननं कृत्वा पुनरागच्छति। टकारोच्चारणसन्दर्भे जिह्वा उपरि गत्वा मूर्धास्थानं स्पृष्ट्वा आगच्छति। अतः स्पृष्टप्रयत्नं तेषां स्पृष्टता।
ईशस्पृष्टवर्णाः के? अन्तस्थः अन्तस्थानाम् अन्तस्थाः। अन्तस्थाः इत्युक्ते य र ल व। य र ल व। य र ल व इति एते वर्णाः ते अन्तस्थाः। तेषां प्रयत्नः कः इति चेत् ईशस्पृष्टप्रयत्नः इत्युक्ते ईशत् स्पृशन्ति। तत्र स्पृष्टवर्णेषु यथा जिह्वा व्यवहारं करोति तदपेक्षया किञ्चित् न्यूनं करोति प्रयत्नं। तत्र ईशस्पृष्टता। य च इत्यत्र यथा स्पर्शः भवति तादृशः स्पर्शः यकारोच्चारणसन्दर्भे नास्ति। यद्यपि स्थानं समानं परन्तु प्रयत्नः भिन्नः। ईशस्पृष्टः। संवृतः विवृतः। संवृतस्तु अकारस्य भवति, अन्येषां नास्ति। विवृतः प्रयत्नः कस्य? स्वराणां। स्वराणाम्। अन्येषां केषां? ऊष्मवर्णानाम्। ऊष्मवर्णानां स्वराणां च विवृतप्रयत्नः इति एवं चतुर्विधाः तत्र प्रयत्नाः। आभ्यन्तराः प्रयत्नाः सवर्णसंज्ञायाम् आश्रयन्ते चत्वारः। ते स्पृष्टता, ईशस्पृष्टता, विवृतता, संवृतता, विवृतता इति। इदानीं अ अ अ इति त्रयो अकाराः उदात्त अनुदात्त स्वरिताः प्रत्येकं सानुनासिका निरनुनासिकाश्च ह्रस्वदीर्घप्लुतभेदात् अष्टादशदा भिद्यन्ते। सवर्णाः इत्युक्तम्। अ इति अकारस्य बाह्यप्रयत्नभेदे सत्यपि बाह्यप्रयत्नः भिन्नः, परन्तु एतेषाम् आभ्यन्तरप्रयत्नः समानः अस्ति वा? तथा अकारस्य आकारेण सह प्रयत्नः समानः अस्ति वा? ह्रस्वस्य अकारस्य दीर्घेण आकारेण सह समानः प्रयत्नः अस्ति वा? स्थानं समानं। स्थानं समानं, प्रयत्नः समानः वा? विवृतं स्वराणां प्रयत्न भी समान है। ह्रस्वस्य अकारस्य दीर्घाकार ह्रस्व आकार का प्रयत्न संवृत होता है, दीर्घ आकार का प्रयत्न विवृत होता है, तो प्रयत्न भिन्नः। तर्हि सवर्ण संज्ञा भवति वा? न भवति। परन्तु अत्र भवति। कथम् इति चेत् अस्माकं प्रतिज्ञा कथं वर्तते? अयुन् इति सूत्रे अत्र अकारः यद्यपि संवृतः लोके तथापि अत्र विवृतः प्रतिज्ञायते। अयुन् सूत्र के संदर्भ में हमने पढ़ा था कि ये जो आकार है, अयुन् का जो आकार है, ये विवृत है। प्रक्रिया दशायां प्रक्रियार्थम् अत्र किं कृतं? सवर्णसंज्ञा लाभः यथा स्यात् इत्येवम् अर्थम् अत्र अकारः विवृतः प्रतिज्ञातः। यद्यपि लोके संवृतः अकारः तथापि अत्र शास्त्रे विवृतः प्रतिज्ञायते। एवं च त्रयोपि अकाराः ह्रस्वदीर्घप्लुताः त्रयोपि विवृताः इत्येव, विवृतप्रयत्नवन्तः। एवं च त्रयो अकाराः उदात्त अनुदात्त स्वरिताः प्रत्येकं सानुनासिकाः निरनुनासिकाश्च ह्रस्वदीर्घप्लुतभेदात् अष्टादशदा भिद्यन्ते। अवगतं वा? एते सर्वे अपि समानः। स्थानमपि समानम्, एतेषां प्रयत्नमपि समानः। आस्ये मुखे यः प्रयत्नः, आभ्यन्तरप्रयत्नः, सः समानः वर्तते। सानुनासिकं निरनुनासिकता, सानुनासिकता निरनुनासिकता, संवृतता, उदात्तता अनुदात्तता, स्वरितता इति एतत् सर्वं बाह्यप्रयत्नविषयः। तत्र तेषाम् अत्र परिशीलनं नास्ति सवर्णसंज्ञायाम्। अतः तान् विहाय, बाह्यप्रयत्नं विहाय आभ्यन्तरप्रयत्नः समानः अस्ति इति कारणेन सर्वेषां तेषाम् 18 भिन्नानाम् अवर्णानां परस्परं सवर्णसंज्ञा भवति। अवगतं वा? इसमें ईषद विवृत प्रयत्न इसमें लिखा नहीं, संवृत विवृत ईषद विवृत। वो ईषद विवृत उसमें लघु कौमुदी में दिया हुआ है।
अच्छा अच्छा ओके ईषद् विवृतम् इति किमपि नास्ति, विवृतमेव, ईषद् विवृतम् इति नास्ति। ओ अच्छा, सिर्फ लघु हाँ कौमुदी में सिर्फ उसी में लिखा है यल द हाँ शल शल का हाँ, शल् वर्णानां वा? शल वर्णानाम हाँ हाँ, हाँ तत्र लघुकौमुदी मध्ये तथा प्रदर्शितम्, ईषद् विवृतम् ओहो इति। हाँ, ओके अन्यत्र कुत्रापि तथा न लभ्यते। अच्छा, शल और स्वर दोनों को विवृत ऐसा ही बताया गया। हाँ, काशिका का विवृतम् ऊष्मणां स्वराणां तथा। ओके ओके एवम् अकारः यथा 18 भिद्यते एवं तथा इवर्णः, तथा उवर्णः, तथा ऋवर्णोऽपि। लृवर्णस्य दीर्घाः न सन्ति। लृ इति वर्णः यः वर्तते अस्य दीर्घः नास्ति, ह्रस्वः प्लुतश्च इति विभागद्वयम्। लृवर्णस्य दीर्घाः न सन्ति, तं 12 प्रभेदम् आचक्षते जनाः। संध्यक्षराणां ह्रस्वा न सन्ति। संध्यक्षराः के? ए ऐ ओ औ। ए ऐ ओ औ इति एते संध्यक्षराः। संध्यक्षराणां ह्रस्वा न सन्ति, ह्रस्ववर्णाः न सन्ति तेषाम्। ए ऐ इति यथा कन्नडभाषायां वदन्ति, तमिळ् मध्ये अपि स्यात् तथा। ह्रस्व एकारः वर्तते वा तत्र तमिळ् मध्ये? अस्ति इति ह्रस्व मन्ये। एकार आम् आम् वर्तते वर्तते। तथा संस्कृतभाषायां तथा नास्ति। संस्कृतभाषायां दीर्घ एव, दीर्घा संध्यक्षराः तथैव प्लुताश्च। संध्यक्षराणां ह्रस्वा न सन्ति, तान्यपि 12 प्रभेदानि आचक्षते। अन्तस्थाः द्विप्रभेदाः। अन्तस्थाः के? यरलवाः खलु? यरलवा अन्तस्थाः। तत्र रेफवर्जिताः, रेफमेकं वर्जयित्वा। यवल यरलव अन्तस्थः, तत्र रेफं वर्जयित्वा यवल इति ये सन्ति यवलाः द्विप्रभेदाः। द्विविधं तेषां द्वैविध्यं वर्तते। कथम् इति चेत् सानुनासिकाः निरनुनासिकाश्च। सानुनासिकाः यवलाः, निरनुनासिकाः यवलाः। स्थानमपि समानं। तेषां य इति यकारस्य सानुनासिकस्य, य इति निरनुनासिकस्य च स्थानं समानं, प्रयत्नोऽपि समानः। अतः परस्परं सवर्णसंज्ञको भवति। य इत्युक्ते सानुनासिकयकारोऽपि गृह्यते, निरनुनासिकयकारोऽपि, वकारोऽपि एवं लकारश्च। रेफस्य अस्ति वा सवर्णसंज्ञा इति चेत् रेफस्य ऊष्मवर्णानां च किं नास्ति? सवर्णसंज्ञा नास्ति। रेफोष्माणां सवर्णाः न सन्ति। ऊष्मवर्णाः के? शशसः ऊष्माणः। शशसः एते ऊष्मवर्णाः। येषां शशसः इति एतेषां वर्णानां किं नास्ति? सवर्णा नास्ति। रेफ ऊष्माणां वर्णानां किं न सन्ति? सवर्णा न सन्ति। वर्ग्यः वर्गेण सवर्णसंज्ञको भवति। वर्गीयः व्यञ्जनः तेनैव वर्गीयेन व्यञ्जनेन सह किं भवति? सवर्णसंज्ञको भवति। वर्ग्यो वर्गेण सवर्णः। अवगतं वा? एतत् कोष्टकं पश्यन्तु। एवम् उदात्तस्य कुत्रापि स्वरचिह्नः नास्ति। कथं तस्य स्वरचिह्नं कथं भवति इति कुत्रापि न प्रदर्श्यते। वैयाकरणाः वयं किं कुर्मः इति चेत् सौकर्यार्थं तत्र प्लस् मार्क् अस्माभिः प्रदर्श्यते। वेदपुस्तकेषु तावत् तथा प्रदर्शनं नास्ति। उदात्तस्य किमपि चिह्नं नास्ति। अनुदात्तस्य अस्ति, स्वरितस्यापि च अस्ति ऊर्ध्वरेखा, परन्तु उदात्तस्य कुत्रापि प्रदर्शनं नास्ति। वयं तावत् वैयाकरणाः सौकर्यार्थम् एकं प्लस् चिह्नं प्रदर्शयामः।
उदात्तः अनुदात्तः स्वरितः एते सानुनासिकानामपि भवति निरनुनासिकानामपि भवति इत्युक्ते ह्रस्वः अकारः इदानीं द्विविधः सम्पन्नः खलु ह्रस्वः अकारः सानुनासिकः निरनुनासिकः द्वयोरपि त्रैविध्यं वर्तते उदात्त अनुदात्त स्वरितः उदात्त अनुदात्त स्वरितः इति कति अकाराः इदानीं ह्रस्वाकारः षट्प्रकारकः सानुनासिकः उदात्तः सानुनासिकः अनुदात्तः सानुनासिकः स्वरितः एवं निरनुनासिकः उदात्तः निरनुनासिकः अनुदात्तः निरनुनासिकः स्वरितः ह्रस्वाकारः इदानीं षड्विधः एवं वा एवं दीर्घोऽपि षड्विधः आहत्य कति इदानीं उदात्त अनुदात्त स्वरित सानुनासिक निरनुनासिकः इति ह्रस्वस्य अकारस्य प्रभेदः एवं दीर्घस्यापि ह्रस्वस्य षट् प्रभेदः दीर्घस्यापि षट् प्रभेदः एवं प्लुतस्यापि षट् प्रभेदः आहत्य कति 18 एवं वा 6 into 3 18 एवं च आहत्य 18 प्रभेदाः अकारस्य भवति अवर्णस्य भवति एवं इवर्णस्यापि एवं उवर्णस्यापि ऋवर्णस्य 40 इति अन्यत्र वर्तते 40 इति दल्दवर्णयोर्मितः सावर्ण्यं वाच्यम् इति तदग्रे अस्ति अस्मिन्नेव पुस्तके अग्रे वर्तते तद् यदा भवति प्रसङ्गः तदा पश्यामः भवतु वा अत्र समापयामः अवगतं वा किमपि प्रष्टव्यं किमपि अस्ति वा महोदय लौकिकव्यवहारे प्रयतनम् इति अस्ति वा कर्तुं शक्यते प्रयतनं प्रयत्नः प्रयतनं यतनम् इति यति प्रयत्ने इति धातोः लिट् प्रत्ययः क्रियते यतनं यजयाच यत विच्छ प्रच्छ रक्षो नङ् इति नङ् प्रत्ययश्च विधीयते तत्र यति प्रयत्न इति धातोः नङ् प्रत्ययोपि विधीयते लिट् प्रत्ययश्च विधीयते तत्र उभयं साधु प्रयतनम् अन्यत् प्रयत्नः इति उभयमपि साधु समानार्थः एव किल प्रयत्नः इत्यस्य निष्पत्तिः कथं महोदय यति प्रयत्न इति धातोः नङ् प्रत्ययः प्रउपसर्गपूर्वकः उपसर्गपूर्वकः यत् यति प्रयत्ने ईकारः लुप्यते यत् न यत्नः उदात्त अनुदात्त स्वरित कैसे उच्चारण करना है ये उदात्त उच्चैः उदात्तः नीचैरनुदात्तः समाहार स्वरितः एवं जैसे इत्यस्य उच्चारणस्य सन्दर्भे कण्ठस्य यत् स्थानं वर्तते कण्ठम् इति स्थानं तत्र उच्चैः भागे उपरितनभागे तत्र कण्ठे एव उच्चैः भागे तत्र सङ्गीतज्ञाः सम्यक् तेषाम् अनुभवः सम्यक् स्यात् तेषाम् अत्र पिच् इति वा अथवा किमपि तेषां वर्तते अहं सङ्गीतज्ञः नास्मि तत्र स्थानभेदः कथं तेषां भवति इति अहं सम्यक् न जानामि परन्तु अत्र कण्ठभागे तावत् ऊर्ध्वभागः इति कश्चन कण्ठे एव अधोभागः इति कण्ठे एव समाहारः इति कण्ठे एव ऊर्ध्वभागम् अधोभागं च एते निष्पादयन्ति तत्र ऊर्ध्वदेशात् निष्पन्नस्य उदात्त इति संज्ञा अधोदेशे निष्पन्नस्य अनुदात्तः इति संज्ञा अ इति कण्ठस्थानिकः अकारः स एव यदा कण्ठस्य ऊर्ध्वभागात् यदा निष्पद्यते सः उदात्तसंज्ञको भवति उदात्तगुणयुक्तो भवति उदात्तसंज्ञकः न उदात्तगुणयुक्तो भवति
एवम्। अ इत्येवम्। अ इति उच्चारणसन्दर्भे कण्ठः विवृतः भवति। कण्ठस्य ऊर्ध्वदेशात् अ इति उच्चारणम्। इदानीं कण्ठादेव अकारः उच्चार्यते, परन्तु तत्र कण्ठस्य अधोभागात् इति। आजकल के व्यवहार में कहीं ये उपयोग करते हैं क्या? कुछ टीचर्स अनुदात उदात स्वरित इसको आप उसमें नहीं देख सकते। जैसे ये जो है ना, जैसे आप भाषाओं का अपना एक ट्यूनिंग होता है। हाँ एक संगीत के उसमें होता है वो। हाँ तो उसमें एक उसको क्या बोलते हैं, उसको एक्सेंट भी नहीं बोल सकते उसको, एक स्वर ही होता है उसका। एक जैसे तंत्री लय होता है, तंत्री का एक स्वर होता है, वैसे भाषा जो है अपनी श्रुति इति कथयामः संगीतभाषायां। श्रुति वा? षड्जा पञ्चमा इति श्रुति। एवमेवमेवं स्यात्। तत्र काकु इत्यादि ध्वनिः भवति। तत्र परिहासः ते एव शब्दाः, परन्तु क्वचित् परिहासं बोधयन्ति, क्वचित् यातातथ्यं बोधयन्ति। एवमस्ति वा? क्वचित् प्रश्नं बोधयन्ति। आगतो वा? आगतो वा इत्यस्य को अर्थः? अरे अनेन अहं नागच्छामि इति उक्तम्, इदानीम् आगतो वा? आगतो वा? अत्र कः तात्पर्यम्? आगतो वा? आगतो वा? आगतो वा? अत्र उदात्त अनुदात्तयोरेव भेदः। शब्दः समानः एव खलु? अत्र ध्वनिः एवमपि भवति। उदात्तानुदात्तयोः तावत् भेदेन अर्थभेदः भवति। लोके तथा दृश्यते, वेदे तु सुतरां भवति तथा। वेदे तु इतोपि तत्र पूर्वं व्यवहारेपि सस्वरः आसीत् इति उच्यते। अद्यत्वेपि अपेक्षितमस्ति तत्। अद्यत्वेपि इदानीं यदि विस्वरः एकश्रुति आगतो वा इति सर्वदा यदि एकमेव उच्यते, एकेन स्वरेण उच्यते, तर्हि भाषासु सौन्दर्यं नास्ति। आगतो वा? आगतो वा? एतत् सर्वं किमर्थम् एतत् ध्वनिभेदः किमर्थम् इति चेत् तत्र तात्पर्यभेदः अस्ति इति कारणेन। एवं खलु? आगतशब्दः वा शब्दः एतद्द्वयं वर्तते वाक्ये, परन्तु स एव शब्दः अन्यथा उच्चार्यमाणः अन्यमर्थं बोधयति, अन्यथा उच्चार्यमाणः अन्यमेव अर्थं बोधयन्ति। कथम् अर्थभेदः जायते? तेनैव शब्देन। क्रमोऽपि न व्यत्यस्तः, शब्दोऽपि न व्यत्यस्तः, अर्थभेदः कथं जायते इति चेत् उदात्तभेदात् अनुदात्तभेदाच्च खलु? ये तव्य और तव्यत प्रत्यय दोनों के अंतिम रूप एक ही होता है, उसमें स्वर भेद होता है ना, तव्य और तव्यत। तव्य शब्द जो तव्य प्रत्यय में होता है क्या है, आदि उदात्त हो जाता है। ता में उदात्त होता है। तव्यत प्रत्यय करेंगे तो तित स्वरित स्वरित हो जाता है। स्वरितम उसमें स्वर भेद के वजह से अर्थ में कुछ परिवर्तन होता है क्या? तव्य तव्यत में ज्यादा नहीं, क्योंकि वो दोनों सब एक ही अर्थ में प्रयुक्त है। तव्य तव्य अनियर ये तीनों प्रत्यय जो है समान अर्थ में प्रयुक्त है। स्वर का ही व्यत्यास। ये जो उदाहरण काफी बार भागवतम में भी वृत्रासुर के कहानी में त्वष्टा ने उन्होंने उच्चारण करने के समय उन्होंने वृत्रासुर को मार इंद्र, उसमें स्वर भेद का
हाँ स्वरभेद का उदाहरण दिया है। वो स्वरभेद का उदाहरण है या उधर दूसरा अक्षर हाँ, का? अक्षर का भेद नहीं है। इंद्रशत्रु वर्धस्व इति उच्यते। हाँ हाँ हाँ, इंद्रशत्रुर्वर्धस्व इत्यत्र इंद्रः शत्रुः यस्य, इंद्र है शत्रु जिसका, कौन है वो? हाँ वृत्र, असुर। वृत्र। हाँ, हाँ वो वो बढ़े, उसका हाँ वृद्धि हो, हाँ उसकी वृद्धि हो, तो वो कौन बढ़ेगा? असुर हाँ ही बढ़ेगा, हाँ है ना। इंद्रस्य शत्रुः वर्धस्व, अब तत्पुरुष समास भी करेंगे तो उसमें भी क्या होगा? इंद्र का जो शत्रु है, इंद्र का शत्रु कौन है? वृत्रासुर। वृत्रासुर। वो हाँ वृत्रासुर बढ़े, तो षष्ठी हाँ समास में भी और बहुव्रीहि समास में दोनों में भी अर्थ समान ही है। हाँ परंतु उन्होंने क्या कर दिया, शत्रु शब्द एक है जो हाँ सामान्यतः प्रयुक्त है हाँ विपक्ष, विपक्षन इस अर्थ में। हाँ, परंतु शत्रु शब्द का वहां के जो ऋषि थे उन्होंने क्या कर दिया, पुरोहित जो थे उन्होंने क्या कर दिया, शातयिता शत्रु, संहारकः शत्रु इति कर, हो शातयिता शत्रु। तो इंद्र संहार करने वाला है जिसका, वो बढ़े कर दिया। तो अब ये असुर जितना भी बढ़ेगा उसका संहार करने वाला इंद्र ही होगा। हो हाँ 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 बढ़ेगा तो ये असुर ही बढ़ेगा, परंतु उसका शक्ति, उसकी जो शक्ति है वो वृद्धि होगी, परंतु उसका संहार करने वाला हमेशा इंद्र ही रहेगा। हाँ इंद्र जो शातयिता है, इंद्र जो संहारक है, जिस जिसका, जिस वृत्र का, वो बढ़े। अब वृद्धि तो इसकी होगी, किसकी? असुर की। हाँ असुर बढ़ेगा, परंतु जितना भी बढ़ेगा वो संहारक इंद्र ही होगा उसका। हाँ हाँ यानी इंद्र एक ना एक दिन उसको संहार करेगा, ऐसा हो जाए। तो शत्रु शब्दस्य तत्र अर्थभेदः कथं सिद्ध्यति तत्र इति चेत् तत्र स्वरभेदः, शातयिता शत्रुः इति त्रिजन्तः। अच्छा, शत्रु शब्द का स्वर भेद की वजह से अर्थ भेद हो जाता है। जी जी। तो एक अर्थ तो में वहां शातयिता शत्रु, हाँ, दूसरे में जो विपक्षिन, जो शत्रु है, एनिमी, इस अर्थ। हाँ अच्छा अर्थभेदः जायते स्वरभेदेन। एवं एवं च वर्गेण सवर्णः। अस्तु वा, समापयामः। अग्रिम वर्गः तावत् अस्माकं देवालये रथोत्सवकार्यक्रमः वर्तते। 18 दिनाङ्कात् आरभ्य तस्य पूर्वसिद्धता एवं प्रिपरेशन्स् इत्यादिकं वर्तते। अतः कदा 31 भविष्यति पाठः, भवतु वा? 31 वारद्वयं तावत्, तत्र सप्ताहद्वयं तावत् अहम् अत्रैव व्यस्तो भवामि। तदनन्तरं 31 अथवा तन्मध्ये 28 इत्यारभ्य यदा यदा भवन्तः सावकाशाः भवन्ति मां सूचयितुं शक्यते वा? भवद्भिः मां सूचयन्ति निश्चयेन वा? महोदय, निश्चयेन। सूचयन्तु। तस्मिन् सप्ताहे अधिकां नाम तत्र दिनत्रयं वा दिनचतुष्टयं वा कुर्मः पाठः तस्मिन् सप्ताहे। मार्च् मासस्य 28 इत्यारभ्य, 28 दिनाङ्कात् आरभ्य तस्मिन् सप्ताहे यावत् सम्भवं पाठं कुर्मः। एकमेव न, अधिकं कुर्मः। तत्र मां सूचयन्तु कृपया। अस्तु अस्तु, मिलामः तर्हि। सर्वेभ्यः धन्यवादः। धन्यवादः। धन्यवादः महोदय। धन्यवादः। राम राम राम।